दशकं 41 पूतना देहदाहः कृष्णलालन आह्लादः च व्रजेश्वरशौरिवचो निशम्य समाव्रजन् अध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वां निशम्य गोपीवचनात् उदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तम् त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन् उच्चतरो हि धूमः शङ्काम् अधाधागरवः किमेषः किं चान्दनो गुलवो तवेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद् भवतामपि स्यात् इत्युल्लपन् वल्लवतल्लजेभ्यः त्वं पूतनाम् आतनुता सुगन्धिं चित्रं पिशाच्यानः हतः कुमारः चित्रं पुरैवा कतिशौरिणेधम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत् दिने दिनेत प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासाद् अयि वासुदेव प्रमोदसान्द्रपरितो विरेजे गृहेषु ते कोमलरूपहास मितकथा सङ्कुलिता कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमद्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन एह्येहि मामित्युपसार्य पाणि त्वयीश किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात् करं गोपवधूजनेन नीतस्त्वमात्राम्र सरोजमाला व्यालं विलोलम्बतुलाम् अलासीः निपाययन्ती स्तनमङ्कगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कथमां न भेजे सतादृश पाहि हरे गदान्मां श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।